शुक्लां वरदरं विष्णुं शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणामधिपस्य पालनीं प्रजासुवृत्तिं यमयं तवेदितुं सवर्णिलिङ्गी विदितः समाययौ युधिष्ठिरं द्वैतवने मनि निचरः कृतप्रणामस्य महीं महीभुजे जितां सपत्नेन निवेदयिष्यतः। कृतप्रमाणस्य प्रणामस्य महीभुजे जितां सपत्नेन निवेदयिष्यतः। कृतप्रणामस्य महीभुजे जितां सपत्नेन निवेदयिष्यतः। न विव्यथे तस्य मनो न हि प्रियं प्रवक्तुमिच्छन्ति मृषा हितैषिणः। न न वि न विद्यते तस्य न हि मनो प्रियं न न हि प्रियम् विव्यथे तस्य मनो न हि प्रियं प्रवक्तुमिच्छन्ति मृषा हितैषिणः। न विद्यते तस्य मनो न हि प्रियं प्रवक्तुमिच्छन्ति मृषा हितैषिणः। अ, अ, कृतप्रणामस्य महीं महीभुजे अ, जितां सपत्नेन निवेदयिष्यतः। न विद्यते तस्य मनः न हि प्रियं प्रवक्तुम् इच्छन्ति अ, मृषा मृषा हि मृषा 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 हितैषिणः। अ, अ, इच्छन्ति प्रवक्तुम् इच्छन्ति न इच्छन्ति न इच्छन्ति किं कर्तुं प्रवक्तुं न न इच्छन्ति। इच्छन्ति। के प्रवक्तुं न इच्छन्ति। के प्रवक्तुं न इच्छन्ति हितैषिणः। हितैषिणः कं प्रवक्तुं न इच्छन्ति। प्रियं प्रवक्तुम् कथं मृषा तर्हि मृ- हितैषिणः हि हितैषिणः मृषा प्रियं प्रवक्तुं न इच्छन्ति। हम्म, अनन्तरं न विव्यथे न विद्यते। अ, विव्यथे नाम किं चलनं। अ, अ, न म- विव्यथे नाम न चलितं न चचाल। कः न चचार किं किं मन किं न चचाल मनः। किं मन कस्य तस्य। तस्य कथं भूतस्य। तस्मिन् भूतस्य निवेदयिष्यतः। हम्म, केन केन हा नास्ति कां निवेदयिष्यतः। कां निवेदयिष्यतः जितां जितावन्तद् विशेषणम्। महीं कीदृशीं महीं जिताम्। कीदृशीं केन जिताम्। सपत्नेन हम्म, कस्मै निवेदयिष्यतः। स्मै महीभुजे कथं भूतस्य पुनः तस्य। कृतप्रणामस्य तर्हि कृतप्रणामस्य महीभुजे जिता सपत्नेन जितां महीं निवेदयिष्यतः तस्य मनः न विव्यते हि हितैषिणः मृषा प्रियं प्रवक्तुं न इच्छन्ति। कृतप्रमाणस्य प्रणामस्य कृतप्रणामस्य महीभुजे सपत्नेन जितां महीं निवेदयिष्यतः। तस्य तस्य मनः न हम्म, विद्यते हम्म, हि प्रियं हितैषिणः मृषा हितैषिणः
हितैषिणः आदौ। हितैषिणः हम्म। मृषा मृषा प्रियं प्रियं प्रवक्तुम्। हितैषिणः मृषा प्रियं प्रवक्तुं न इच्छन्ति। हा। हम्म। तर्हि इदानीं किमुच्यते? अ, तस्य मनः न विव्यथे। तस्य नाम कस्य? किं किं वनेचरस्य। यः गूढचारी आसीत् वनेचरः, तस्य मनः न विव्यथे, तस्य मनः न चलनं प्राप्नोति, अप्राप्नोत्। So it was not, he was not actually, he was very firm. His mind was very firm. सः कथं भूतः इत्युक्तौ सः किमर्थम् आगतः? कृतप्रणामः सः एकः। सः प्रणामं कृतवान्। अनन्तरं सः किमर्थम् आगतः? महीं निवेदयिष्यतः। महीं नाम किं? पृथिवी। मही नाम पृथिवी। पृथिवीं निवेदयिष्यतः नाम कथं तत्र पालनं प्रचलति इति किं वक्तव्यं? कस्य कथमस्ति तत्र? सपत्नेन जिताम्। सपत्नः नाम कः? रिपुः, नाम शत्रुः। शत्रुः सपत्नः। तेन जिता खलु सा। तद्राज्यं तेन जितं। किमर्थं? तत्र द्यूतेन जितं खलु। तत् ज्ञायते खलु। सो दे प्लेड एंड ऑल हा, दैट। सो तादृशी मही नाम कथं किं सः पालयति इति महीभुजे राज्ञे युधिष्ठिराय, नाम धर्मराजाय राज्ञे। So you see the nuance here. Even though he is in the Aranya, even though he is not having any land to administer, he is still called Mahibuje. You see? अतः अतः किमस्ति? राज्यं कादाचित्कं, नाम यदि न भवति चेदपि सः राजा न भवति इति न। He is still considered to be a king, right? तस्य मनः न विव्यते। तर्हि वनेचरस्य मनः न विव्यते। किमर्थम् इति चेत् हितैषिणः। So this is the beauty in Kiratarjuniyam, that the fourth, the last verse, the last part of the verse will have something universal, some universal truth. So Hitaishinah Mrisha Priyam Pravaktum Na Ichanti is applicable anywhere and everywhere. It is like a hitokti. So what is it saying? Hitaishinah. Hitaishi नाम कः? हितं यः वाञ्छति. So whoever is a well-wisher. हितैषिणः मृषाभूतं प्रियं। मृषा नाम किं? मिथ्याभूतं। मिथ्या नाम ज्ञायते? Which is not true. हम्म, हाँ, मिथ्याभूतं प्रियं. But it is very good to hear. Those kind of words they will not like to tell you. Pravaktum na icchanti. Mrisha pravaktum na icchanti. If he is a well-wisher, he will tell you the truth. And truth, every time we know that we will get afterwards. Hitam manohari chaturlabham vachaha. Hitam manohari chaturlabham vachaha. It's not possible that it is truth and it is even very good to hear. So many times truth is not very no pleasable, pleasing for us. So that is why we say kadwa sach. Right? So, so therefore, whoever is a well-wisher, they will not tell you something just to please you and which is not real. So they will tell you the reality. That is one thing. And another thing is, अत्र वनेचरः यः अस्ति हि सः कः अस्ति? सः किं सः गूढचारी, हाँ, इज अ स्पाई. So he is a chara, right? Chara. The word chara is also used for spying. So, so these spies have certain qualities. Amaudhyam, amandyam, amrishabhashitvam, abhyuhakatvam chati chara gunaha. Amaudhyam. They should not be ignorant. They should be able to understand, grasp things. Amandyam. They should be very fast, agile. They cannot be slow learners or something like that. They should be a fast learners, right? And amrisha bhashitvam, they should not speak false. I mean, they should be truthful.
and abhyuhakatvam. They should be able to assess and expect what can happen afterwards. So these are charaguna. So something is now happening. So by seeing that, they should be able to predict something else is going to happen, and they should go and report it, right? So they should have all these. So these are some of the traits of the chara or spies. And here we are what talking about mrisha na pravaktum icchanti. So amrisha bhashitvam is one of the traits of a chara. So therefore here he is having that chara guna. Okay. ஜி ஃபர்ஸ்ட் லைன்ல வந்து மஹிபுஜே அது அது என்ன கான்டெக்ட்ல யூஸ் பண்ணிருக்கு? Mahibhuje is what he is addressing whom? ஓ Mahibhuje ஃபார் Nivedayashyata. He is addressing to the king, that is Yudhishthira. నివేదయిష్యతః Nivedayashyata is reporting. రిపోర్టింగ్ Okay. कृतप्रणामस्य अकारान्त पुंलिंग कृतप्रणामशब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं महीं ईकारान्त स्त्रीलिंग मही शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं महीभुजे जकारान्त पुंलिंग महीभुज शब्दस्य चतुर्थी विभक्ति एकवचनान्तं रूपं जिताम आकारान्त स्त्रीलिंग जिता शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं सपत्नेन अकारान्त पुंलिंग सपत्न शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं निवेदयिष्यते There any connectivity issue? केकतन् Yeah. अकारान्त पुंलिंग निवेदयिष्यत शब्दस्य Wait. Nivedayishyatah tasya. ओके तकारान्त Hmm. लिंग निवेदयिष्यत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं Hmm. न अव्ययपदं दिव्यथे Hmm. वि इति उपसर्गपूर्वक Hmm. न वि इति उपसर्गना व्यथ भयचलनयोः इति धातोः लिटि प्रथमपुरुष एकवचनान्त. लिटि प्रथमपुरुषं तस्य दकारान्त पुंलिंग तच्छब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं मन मनः सकारान्त नपुंसकलिंग मनःशब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं न अव्ययपदं हि अव्ययपदं प्रियं अकारान्त पुंलिंग प्रियशब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं प्रवक्तुं तुमुन् Okay. प्रत्ययान्त अव्ययपदम् इच्छन्ति इच्छन्ति ईषधातुः इच्छ इच्छाया लटि प्रथमपुरुषं बहुवचनान्तं. तो मृषा Yeah. आकार Mrisha is actually an abjayam, if I'm not. हाँ, I'll see and confirm afterwards. Hmm. हितैषिणः Hmm. नकारान्त पुंलिंग हितैषिण् शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपम् Hmm. कृतः प्रणामः येन सह कृतप्रणामः तस्य कृतप्रणामस्य मह्याः महीं भुनक्ति भुङ्क्ते इति महीभुक् महीभुज तस्मै महीभुजे हितैषिणः हितम् इच्छन्ति इति हितैषिणः हितम् इच्छति इति हितैषी तस्य ते हितैषिणः. Once recite the shloka. कृतप्रणामस्य महीं महीभुजे जिह्वां सपत्नेन निवेदयिष्यतः न न विव्यथे तस्य मनो हि प्रियं प्रवक्तुमिच्छन्ति मृषा हितैषिणः You have to get along with the swara. வசந்த திலகா சந்தஸ்ல தான் இருக்கு ஆஹ் ஆமா ஆமா இது வம்சவிருத்தம். ஓகே ஓ நான் வசந்த திலகான்னு நினைச்சேன் அதுக்கு சிமிலரா இருக்கு Hmm.
వంశవృత్తం వంశ వంశస్థవృత్తం వంశస్థవృత్తం ఓకే. ఓకే.